शिक्षणकेन्द्रे गच्छसि वा? न, मम दृष्टिशक्ति क्षीणा अभवत्, अतः अहं शिक्षणकेन्द्रे न गच्छामि। कति अङ्गुलाः सन्ति? 1 2 त्रीणि। कति अङ्गुलाः? 1 2 त्रीणि 4 5। कति अङ्गुलाः सन्ति? 1 2 त्रीणि 4 5 6 7 8 9 10। अतः तव दृष्टिशक्ति सम्यक् अस्ति। इत्यल्प व्यवधाने दृष्टिशक्ति परीक्षणं न भवति। मम दृष्टिशक्तिं न जानामि, परन्तु तव विचारशक्ति अतिशय क्षीणा।